इदानीं प्रोफेसर रमाकांत पांडेय महोदयैः, प्रोफेसर भगवत शुक्ल शरण महोदयैः अतीव गभीरं व्याख्यानम् अत्र प्रदायि। तत्र प्रोफेसर रमाकांत पांडेय वर्येण उक्तं यत् कर्म द्विविधम् इति शेखरेण उक्तम्। उद्भूत कर्म, अनुद्भूत कर्म। सर्वं कारकं द्विविधम्। कर्मपि द्विविधम्, अपादानमपि द्विविधम्, संप्रदानमपि द्विविधम्। कर्तुः भेदः वर्तते, परञ्च कर्तुः अपि द्वैविध्यम्। उद्भूतं कर्म, अनुद्भूतं कर्म यथा तैः प्रत्यपानि, तथैव अपादानमपि उद्भूतम् अनुद्भूतम्, संप्रदानमपि उद्भूतम् अनुद्भूतम्। कथं ज्ञायते? यतोहि कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा विधीयते। तत्र कर्म कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयत्वेन इच्छोद्देश्यस्य कर्मसंज्ञा भवति। यत्र एतादृशं कर्म न भवति, कुत्रचित् फलाश्रयस्तु वर्तते परञ्च इच्छोद्देश्यं नास्ति, तदर्थं पाणिनिना पृथक् सूत्रम् अनीप्सितं कर्तुरि तथा युक्तं चानीप्सितम्। कुत्रचित् फलाश्रयः नास्ति, आधारः वर्तते, तत्रापि कर्मत्वेन तस्य प्रयोगः भवति। वस्तुतः अत्र लक्ष्यम् अनुसृत्यैव भगवता पाणिनिना सूत्रं व्यरचि। तत्र कश्चन तर्कः नास्ति यत् अत्र अयं नियमः प्रवर्तते, तर्हि अत्रापि अस्मिन् वाक्येपि एष नियमः प्रवर्तेत इति कश्चन। यतोहि लक्ष्यं यादृशं तादृशं सूत्रं तैः कृतम्। अतः वैकुण्ठम् अधिशेते इत्यत्र आधारः वर्तते, तथापि तत्र वाक्यप्रयोगः तादृशः वर्तते। अतः आचार्यैः अधशीनस्थासां कर्म, अत्र कर्म आधारत्वं वर्तते, तत्र आधारत्वम् अनुद्भूतम्। यतोहि अनेन सूत्रेण कर्मसंज्ञा विधीयते। अतः आधारत्व समानाधिकरण कर्मत्वतः कर्म संज्ञां विधातुम् इदं सूत्रम् आचार्यैः विलेखि, अधिशीनस्थासां कर्म। तथैव सूत्रं वर्तते दिवः कर्म च, करणस्य कर्मसंज्ञा विधीयते। तत्र करणत्व समानाधिकरण कर्मत्वतः कर्मसंज्ञां विधातुम् इदं सूत्रम्। अत्र करणत्वम् अनुद्भूतं, कर्म उद्भूतं। तथैव कथितञ्च इति सूत्रेण कर्मसंज्ञा विधीयते। गां दोग्धिपयः, तर्हि अत्र गवि अपादानत्वं वर्तते, तच्च अपादानत्वम् अनुद्भूतम्। कथितञ्च इति सूत्रेण तत्र यथा तैः उक्तं, वस्तुतः उद्भूतम् अनुद्भूतम् इति कथं ज्ञायते? शब्दशक्तिस्वभावात् तादृशः प्रयोगः दृश्यते। सप्त च ते ऋषयः इति उच्यते, तत्र संज्ञा न बुध्यते। किंच यदा सप्तर्षयः इति उच्यते तदा संज्ञा तत्र समायाति। तथैव शब्दशक्तिस्वभावः वर्तते। शब्दशक्तिस्वभावे प्रयोगः व्यवहारः नियामकः वर्तते, तादृशव्यवहारः वर्तते। तथैव कर्मसंज्ञा यत्र विधीयते तत्र तु द्वितीया भवति। अथ च तत्र द्वितीयार्थः विषयः वर्तते, द्वितीयार्थस्य वैविध्यं। तत्र द्वितीयायाः कर्म अर्थः शक्तिः कारकं शक्तिमत् संक्षेपेण उच्यते। शक्तिः कारकं शक्तिमत् कारकम् इति पक्षद्वयं वर्तते। यदा कर्म द्वितीयार्थः
तदा शाब्दबोधे मम प्रकृत्यर्थस्य कर्मणि अभेदेन अन्वयः भवति। ग्रामं गच्छति देवदत्तः, तर्हि देवदत्ता भिन्न कर्तृवृत्ति, ग्रामाभिन्न कर्मवृत्ति, संयोगानुकूल वर्तमानकालिको व्यापारः। यदा कर्मत्वं द्वितीयार्थः शक्तिः कारकं, तदा शाब्दबोधे भिन्नता समायाति। तत्र कर्मत्वं द्वितीयार्थः तदा प्रकृत्यर्थस्य निष्ठत्वसम्बन्धेन अन्वयो भवति। अथ च कर्मत्वस्य फले निरूपकतासम्बन्धेन अन्वयो भवति। कर्मवृत्ति अथवा ग्रामवृत्ति यत् कर्मत्वं तन्निरूपकं यः संयोगः, तथैव कर्तृत्वं यदि शक्तिः वर्तते, तृतीयार्थः कर्तृत्वं, तदा शाब्दबोधे वैलक्षण्यम्। यदा कर्ता तृतीयार्थः, तदा शाब्दबोधे वैलक्षण्यम्। अत्र एका इयं सरणिः शाब्दबोधस्य। इयं कारक विभक्तिः वर्तते, कारक द्वितीया विभक्तिः। तथैव उपपद विभक्तिः। वस्तुतः उपपद विभक्तिः अथ च कर्म प्रवचनीय युक्ते द्वितीया। अत्र आदौ कर्म प्रवचनीय संज्ञा विधीयते, ततः कर्म प्रवचनीय युक्ते इति सूत्रेण द्वितीया विधीयते। च कुत्रचित् साक्षात् द्वितीया विधीयते, यथा अभितः परितः समयानिकषाः प्रतियोगे द्वितीया। यत्र कर्म प्रवचनीय संज्ञाम् आश्रित्य द्वितीया विधीयते, तत्रापि द्वितीया उपपद विभक्ति वर्तते। तत्र द्वितीयायाः सम्बन्धो अर्थः। यथा वृक्षं प्रति विद्योतते विद्युत्, अत्र लक्ष्य लक्षण भाव संबंधः। वृक्षं प्रति सिंचति इत्यत्र प्रति इत्यस्य लक्षणेक्थं भूताख्यान भाग वीप्सा अर्थे प्रति इत्यस्य कर्म प्रवचनीय संज्ञा विधीयते। कर्म प्रवचनीय युक्ते द्वितीया इति सूत्रेण द्वितीया विधीयते। तत्र कर्म प्रवचनीय युक्ते द्वितीया, कुत्र द्वितीया स्यात्? तत्र संबंधस्य यो हि प्रतियोगिवाचकः शब्दः, तत्र द्वितीया विधीयते। अत्र वृक्षं प्रति विद्योतते विद्युत् इत्यत्र द्वितीयायाः अर्थः व्याप्य व्यापक भाव संबंधः। तर्हि वृक्ष विशिष्टं सेचनं वैशिष्ट्यंच व्याप्य व्यापक भाव संबंधेन, अथवा द्वितीयार्थः व्यापकत्वमिति उच्यते। तदा वृक्षनिष्ठया व्याप्यता, तादृश व्याप्यता निरूपिता या व्यापकता। अत्र वृक्ष पदार्थस्य निरूपितत्व संबंधेन द्वितीयार्थे व्यापकतायाम् अन्वयः। तर्हि वृक्षनिष्ठा या व्याप्यता, तादृश व्याप्यता निरूपिता या व्यापकता, तादृश व्यापकतावत् सेचनम्। तथैव यत्र यत्र विष्णुं प्रति लक्ष्मी, अत्रापि द्वितीया वर्तते। अत्र द्वितीयार्थः स्वस्वामी भाव संबंधः। तत्र विष्णु विशिष्टा लक्ष्मी वैशिष्ट्यंच स्वस्वामी भाव संबंधेन, अथवा स्वत्वं द्वितीयार्थः विष्णु निरूपितं यत् सत्वं तत्सत्ववती लक्ष्मी। तथैव कारक विभक्तावपि यत्र द्वितीया कारक विभक्ति भवति, तत्रापि द्वितीयायाः संबंधो अर्थः इति प्राच्यैः उक्तम्। यथा अकथितञ्च, प्राच्यैः तैः प्रत्यपादि अकथितञ्च इति सूत्रेण द्वितीया विधीयते। अत्र गाम्दोग्धिपयः, तर्हि
प्राच्ये हि उच्यते अत्र गाम् इत्यत्र गोपदोत्तर द्वितीयायाः सम्बन्धः अर्थः। कथं? यतोहि अत्र इयं द्वितीया षष्ठ्यपवादभूता। यदि अकथितं च इति सूत्रं न स्यात् तदा अपादानत्वस्य अविवक्षायां का विभक्तिः स्यात्? तदा षष्ठी स्यात्। अतः अपादानत्वस्य अविवक्षायां शेषे षष्ठी इति सूत्रेण षष्ठी प्राप्यते, सा च षष्ठी सम्बन्धे भवति। अतः अत्र अपवादभूता द्वितीया विभक्तिः इत्यस्यापि सम्बन्धो अर्थः। अतः द्वितीयायाः सम्बन्धो कारक द्वितीयायाः सम्बन्धो अर्थः प्राच्यानां मते। तर्हि मन्ये सम्बन्धः व्यापकीभूतो अर्थः वर्तते। तर्हि गो सम्बन्धि पयः कर्मकं दोहनम् इति प्राच्यानाम्। नव्यैः उच्यते यत् नहीं, अत्र अपवादभूतत्वेनैव द्वितीयायाः सम्बन्धः अर्थः इति वक्तुं न शक्यते। यतोहि सर्वत्र सम्बन्धे षष्ठी प्राप्नोति, अथ च षष्ठीं सर्वत्र प्रबाध्य द्वितीयादि विभक्तिः विधीयते। तर्हि सर्वत्रैव सर्वासां विभक्तीनां सम्बन्धः अर्थः स्यात्, परञ्च प्राच्यैरपि सर्वत्र विभक्तेः सम्बन्धः अर्थः इति न स्वीक्रियते। अतः तैः नव्यैः उच्यते तथैव यथा सर्वत्र भवद्भिरपि न स्वीक्रियते तथा कर्म प्रवचनीय युक्ते द्वितीया कर्मणि द्वितीया अकथितं च इति सूत्रेण विधीयमाना या कर्मसंज्ञा तां कर्मसंज्ञाम् उद्दिश्य या द्वितीया विभक्तिः कर्मणि द्वितीया इति सूत्रेण विधीयते तस्याः द्वितीयायाः कर्म एव अर्थः। अतः गोकर्मकं पयः कर्मकं दोहनमिति। अष्टाध्याय्यां पाठसंरचनायां यो हि क्रमः वर्तते कर्मसंज्ञां कारकसंज्ञाम् आश्रित्य, तत्र सर्वादौ प्राथम्येन अपादानसंज्ञा विहिता। तत्र अपादानसंज्ञा विधाने हेतुः वर्तते। अपादानम् उत्तराणि कारकाणि बाधन्ते। तत्र गाम्दोग्धिपयः इत्यत्र यदा तुः धातोः व्यापारद्वयार्थकवाचकः धू धातुः वर्तते, तदा भाष्यकारैः उक्तं यत् अत्र फलाश्रयत्वेन गो इत्यस्य कर्मसंज्ञापि प्राप्नोति, अथ च विभागाश्रयत्वेन गो इत्यस्य अपादानसंज्ञापि प्राप्नोति। उभयोः संज्ञयोः प्राप्तयोः का संज्ञा स्यात्? तर्हि पाठ संरचनाम् आश्रित्य आदौ अपादानसंज्ञा वर्तते, अतः अपादानम् उत्तराणि कारकाणि बाधन्ते इति धिया अत्र अपादानसंज्ञां कर्मसंज्ञा बाधते, अतः तत्र द्वितीया भवति। तथैव सर्वत्र यथा देवदत्तः ग्रामं गच्छति, अत्र संयोगः वर्तते, व्यापारजन्यः यः संयोगः फलभूतः, फलाश्रयस्य कर्मसंज्ञा विधीयते। तर्हि यथा देवदत्तः ग्रामं गच्छति इत्यत्र संयोगः ग्रामवृत्तिः वर्तते, तस्य संयोगाश्रयत्वात् कर्मसंज्ञा विधीयते, तथैव देवदत्तः अयमपि संयोगाश्रयः वर्तते, तस्यापि स्यात् कर्मसंज्ञा। अतः तत्रापि कर्तृसंज्ञा परा वर्तते, परत्वात् कर्तृसंज्ञा। तत्र क्रमः तादृशः वर्तते। कर्तृसंज्ञा अन्ते वर्तते, अपादानसंज्ञा पश्चात् तत्र अपादानसंज्ञा, ततः संप्रदानसंज्ञा, करणसंज्ञा, आधारसंज्ञा,
कर्म संज्ञा ततः कर्तृसंज्ञा। संज्ञायाः क्रमे अस्ति तत्र वैशिष्ट्यम्। अतएव अपादान संज्ञां प्रबाध्य कर्म संज्ञा विधीयते तो ही परावर्तते। तथैव आधारो अधिकरणम्, आधारस्य अधिकरण संज्ञा विधीयते। आधारः कर्तृकर्म द्वारा फलाश्रयः कर्म भवति, व्यापाराश्रयः साक्षात् कर्ता भवति। तत्र कर्तृकर्म द्वारा यह व्यापाराश्रयः, कर्तृकर्म द्वारा यह फलाश्रयः, तस्य आधार संज्ञा विधीयते, अधिकरण संज्ञा विधीयते। तत्रापि उच्यते यदि साक्षात् आधारस्य कर्म साक्षात् आधारस्यैव अधिकरण संज्ञा स्यात्, तत्रापि एषा शरणी यत् साक्षात् आधारस्य अधिकरण संज्ञापि प्राप्नोति, तथा यथा व्यापाराश्रयः साक्षात् व्यापाराश्रयस्य अधिकरण संज्ञा प्राप्नोति, अथ च व्यापाराश्रयत्वात् कर्तृसंज्ञापि प्राप्नोति, तत्रापि परत्वात् कर्तृसंज्ञा। तर्हि सूत्र क्रम सन्निवेशादेव यत् परत्व व्यवस्था वर्तते, अथवा यत्र पूर्वत्र सिद्धम् इति सूत्र व्यवस्था वर्तते, अथवा पूर्वपरिणत्यन्ताङ्गापवादानाम् उत्तरोत्तरं बलीयः, विप्रच्छेदे परम कार्यं विप्रच्छेदे अपरम कार्यम् इत्यादि यत् बाध्यबाधक भावः वर्तते, तत्र पाठ संरचना माध्यमेनैव एषा व्यवस्था उपपद्यते। विषयः संक्षेपेण मया निरूपितः। पुनः उपस्थितान् सर्वान् प्रणम्य विरमामि। ओम्।